स्वागतमस्ति तत्र भवतां सर्वेषां ईपीजी पाठशालायाम्। अहं डॉक्टर सुधांशुभूषण पंडा अत्र श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे धर्मशास्त्र विभागे सहाचार्य रूपेण कार्यरतो अस्मि। अद्य वयम् ईपीजी पाठशाला मध्ये धार्मिक परंपरा ज्ञानञ्च इति विषयम् आधारीकृत्य पाठं पठिष्यामः। अत्र अस्मिन् पाठे बिन्दुद्वयं वर्तते। तौ भवतः धार्मिक परंपरायाम् आहनिक कर्म श्राद्धं दानम् इष्टापूर्तश्च, धार्मिक परंपरायां मोक्षः ज्ञानञ्च। वस्तुतः मानव सामाजिक प्राणी रूपेण समाजे निवसति। समाजश्च मनुष्याणां समूहो भवति। समाजे निवसतां जनानां कश्चन कर्तव्यबोधः किमपि च सामाजिक दायित्वबोधस्य श्रेणीविभागे यथा विधिव्यवस्थानां पालनम् आगच्छति तथैव दैनन्दिनजीवनं प्रभावयन्ति कर्माणि अपि आगच्छन्ति। यदि खलु मनुष्यस्य पारिवारिक जीवने, सांसारिक जीवने, सामाजिके च जीवने शुभं कर्म नैव भवेत् तर्हि तस्य कर्तव्यपालनेषु बाधा अपि आगमिष्यन्ति इति सामान्यम् इदं तत्त्वम्। अतः सः नूनमेव आहनिक कर्माणि पालयेत् इति धार्मिक परंपरायां भारतीय शास्त्रेषु विचार्यन्ते। तत्र आदौ आहनिक कर्माणि विविच्यन्ते। अन्हि दिवसे क्रियमाणं कर्म विशेषम् आहनिक कर्म भवति। अर्थात मनुष्यस्य दैनन्दिनं विहितम् एव कर्म आहनिक कर्म भवति। आहनिक कर्म त्रिविधं: नित्यकर्म, नैमित्तिककर्म, काम्यञ्च कर्म। येषां कर्मणां करणे अलाभे सति अकरणे प्रत्यवायः तत् नित्यकर्म। एतेषु दन्तधावनं, स्नान शौचादि परिपालनम, आचमनादिकरणम, समिधाधान वंदना, प्राणायामादि परिपालनम, आचमनादिकरणम, गुरुजनानां सेवा, अभिवंदनञ्च प्रमुखं भवति। अभिवादन विषये भगवता मनुना स्पष्टम् उद्घोषितं यत् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। नित्यकर्मसु शौचं प्रमुखं स्थानं गृह्णाति। शौचाङ्गत्वेन आत्मनः बाह्यम् आभ्यन्तरिणं च शौचम् अनिवार्यं भवति। बाह्यशौचं मृज्जलाभ्यां भवति। आभ्यन्तरिणं च प्राणायाम जप तप ध्यान धारणादिभिः सम्पाद्यते। शौच प्रसंगे परिवेशस्य पारिवारिकस्य च वातावरणस्य शौचं विदध्यात् इति तत्रैव उच्यते। अत्र शौचं नाम शुद्धिरेव भवति। पारिवारिकस्य वातावरणस्य परिवेशस्य च शुद्धिकरणेन यथा दुरितप्रभावाणां दूरीकरणं भवति तथैव शोभनप्रभावाणां प्राप्तिश्च भवति इति शौचश्च शुद्धिरेव अस्ति एव महत्वपूर्णं स्थानं। पारिवारिकस्य वातावरणस्य परिवेशस्य च शुद्धिकरणेन यथा दुरितप्रभावाणां दूरीकरणं भवति तथैव शोभनप्रभावाणां प्राप्तिश्च भवति इति शौचस्य शुद्धेश्च अस्त्येव महत्वपूर्णं स्थानं। नैमित्तिकं कर्म निमित्तीकृत्य क्रियमाणं कर्म विशेषं। तानि च ग्रहणस्नानादिकम्, अशौचपालनं, द्रव्याणां शुद्धिश्च भवति। वस्तुतः विभिन्नेषु समयेषु अनुष्ठीयमानेषु ग्रहण संक्रांति अमावास्या प्रभृतिषु यानि यानि विशेषानुष्ठानानि अनुष्ठीयन्ते तानि नैमित्तिक कर्मपदेन अभिधीयन्ते। यदा कदा सूर्योपराग चंद्रग्रहणादीनि भवन्ति
तन्निमित्तं भारतीय धार्मिक परंपरायाम् अभोजनं, देवपूजा निषेधः, जपः तपः स्नानदानादीनां व्यवस्था वर्तते। एतानि सर्वाणि नैमित्तिककर्माणि भवन्ति। अनेनैव प्रकारेण संक्रान्ति अमावास्या प्रभृतिषु अपि कानिचन अनुष्ठानानि विधीयन्ते। तानि अपि नैमित्तिकानि कर्माणि। अशौचनिमित्तम् अनुष्ठीयमान कर्म विशेषम् अपि नैमित्तिकम्। अशौचं तु जननमरणादिकं भवति। शिशुर्जन्म अभिलक्ष्य अशौचं परिपाल्यते, जनस्य मृत्युञ्च अभिलक्ष्य अशौचं परिपाल्यते। तद् अशौचं नैमित्तिकं भवति। मरणाशौचस्य विषये भगवता मनुना सम्यक् उक्तं यत् दशाहं सावमा शौचं सपिण्डेषु विधीयते अर्वाक् सञ्चयनादस्थनां त्रिहम् एकाहम् एव वा इति। कदाचित् द्रव्याणि अपि अशुद्धानि भवन्ति। तेषां द्रव्याणां शुद्धिरपि नैमित्तिकं कर्म भवति। अस्मिन् विषये विभिन्नानां द्रव्याणां शुद्धिः कथं स्यात् इति आकाङ्क्षायाम् उच्यते गौतमेन यत् द्रव्यशुद्धिः परिमार्जनप्रदाह तक्षणनिर्णेजनानि तैजसमार्तिकदारवतान्तवानां तैजसवत् उपलमणिशङ्खमुक्तानां दारुवत् अस्ति भूम्युः आवपनं च भूमेः चैलवत् रज्जुवीदलचर्मणाम् उत्सर्गोवात्यन्तोपहतानां। फलकामनाकाङ्क्षया क्रियमाणं कर्मविशेषं काम्यं कारिरे पुत्रेष्टि यागयज्ञादीनां च अनुष्ठानानि काम्यपदवाच्यानि भवन्ति। एतेषां काम्यकर्मणाम् अनुष्ठानं मनुष्यः ऐहिकपारत्रिकफलप्राप्त्यर्थम् अनुतिष्ठति। अतः एभिः कर्मभिः विभिन्नानां फलानाम् अवाप्तिर्भवतीति भारतीयधार्मिकपरम्परायां विश्वासः। आहन्निककर्मसु गङ्गादीनां तीर्थानां गमनं, तत्र च स्नानतर्पणादीनि प्रशस्यन्ते। तीर्थस्नानविषये मनुः सम्यक् कथयति यत् नदीषु, देवखातेषु, तडागेषु, सरःसु वा स्नानं समाचरेन्नित्यं, गर्तप्रस्रवणेषु च। तत्रैव शङ्खवचनम् अत्र सङ्गच्छते यत् सर्वतीर्थानि पुण्यानि पापघ्नानि सदा नृणां परस्परान् अक्षेपाणि कथितानि मनीषिभिः। सर्वे प्रस्रवणाः पुण्याः, सर्वे पुण्याः शिलोञ्चयाः, नद्यः पुण्या सदा सर्वा, जाह्नवी तु विशेषतः। यस्य हस्तौ च पादौ च मनश्चापि सुसंयतं, विद्या तपश्च कीर्तिश्च सतीर्थफलमश्नुते। नृणां पापकृतां तीर्थं पापस्य समनं भवेत्, यथोक्तफलदं तीर्थं भवेच्छुद्धात्मनां नृणाम् इति। भारतीयपरम्परायां तिलकधारणस्य व्यवस्थापि आह्निककर्मत्वेन विराजते। तदुच्यते मृत्तिका चन्दनं चैव भस्मत्वोऽयं चतुर्थकम्, एभिर्द्रव्यैर्यथा कालम् ऊर्ध्वपुण्ड्रं भवेत् सदा इति। अपि च तिलकधारणं विना कार्यसिद्धिर्न भवतीति ब्रह्मपुराणवचनात् ज्ञायते। तद्यथा यागो दानं तपो होमः स्वाध्यायः पितृतर्पणं भस्मी भवति तत्सर्वम् ऊर्ध्वपुण्ड्रं विना कृतम् इति। आह्निककर्मसु पञ्चमहायज्ञाः। आह्निककर्मसु पञ्चमहायज्ञानां स्थानं सुप्रसिद्धम् अस्ति। ते च पञ्चमहायज्ञाः देवयज्ञः, ऋषियज्ञः, पितृयज्ञः, अतिथियज्ञः, भूतयज्ञश्च। देवेभ्यः आहुतिप्रदानेन देवयज्ञो भवति। नित्यं वेदाध्ययनेन ऋषियज्ञः सम्पाद्यते। पितृभ्यः श्राद्धप्रदानेन पितृयज्ञो भवति। अतिथिसत्कारेण अतिथियज्ञः नृयज्ञो वा भवति। तथैव बलिवैश्वदेवेन भूतेभ्यः बलिप्रदानेन च भूतयज्ञो अनुष्ठीयते। अस्मिन् प्रसंगे भगवता मनुना सम्यक् उक्तं यत् अध्यापनं ब्रह्मयज्ञः, पितृयज्ञस्तु तर्पणं, होमो दैवो बलिर्भौतु, नृयज्ञो अतिथिपूजनम् इति। गौतमश्च
पंचमहायज्ञ विषये स्वमतम् उपस्थापयति तद् यथा देव पितृ मनुष्य भूतर्षि पूजकः इति। एतेषां पंचमहायज्ञानाम् अनुष्ठान विषये स एवापि वक्ति यत् नित्यः स्वाध्यायः पितृभ्यश्चोदकदानं यथोत्साहम् अन्यत् देवपितृमनुष्ययज्ञः स्वाध्यायश्च बलिकर्म इति। परिवारपोषणम् परिवारपोषणस्य कृते भारतीयधार्मिकपरम्परायां समीचीना व्यवस्था कृता वर्तते। ब्राह्मणादयः वर्णाः स्वस्ववृत्तिषु धनोपार्जनं कृत्वा जीवेयुः। आपत्काले ते च श्वेतरवृत्तिं गृह्णीयुरिति शास्त्रपरम्परा। पुनश्च परिवारे यदा आपत्कालः आगमिष्यति तदानीं स्ववर्णोचितवृत्त्या जीवितुम् अशक्तः पुरुषः स्वनिकटवर्तीवर्णवृत्त्या तदशक्ते च अन्यवृत्त्या जीवेत्। समाप्ते च आपत्काले पुनः स्ववृत्तिमेव गृह्णीयादिति धार्मिकपरम्परा वर्तते। अत्र भोजनदानप्रसङ्गे कान् प्रथमं भोजयेत् इति परिवारस्थितजनानां विषये कथयति गौतमः यत् भोजयेत् पूर्वम् अतिथिकुमार व्याधित गर्भिणी शोबासिनी स्थविराञ्जघन्यांश्च। परिवारपोषणक्रमेषु बालकानां कृते यथायोग्यसंस्कारानुष्ठानं तेषां समीचीनवृत्तिदानं कौलिकवृत्तेः शिक्षा प्रभृतीनि कर्माणि भारतीयधार्मिकपरम्परायाम् अपि प्रसिद्धिं भजन्ते। अतिथिसत्कारः आह्निककर्मसु भारतीयधार्मिकपरम्परायाम् अतिथिसत्कारं महत्त्वपूर्णं स्थानं गृह्णाति। अतिथिः कः इति जिज्ञासायां कथयति गौतमः यत् असमानग्रामो अतिथिः एकरात्रिको अधिवृक्षसूर्योपस्थायी इति। गृहम् आगताय अतिथेः यथायोग्यं सत्कारं कुर्यादिति शास्त्रकाराः कथयन्ति। भारतीयधार्मिकपरम्परायाम् अतिथिः भगवतः तुल्यं भवति। यथोच्यते अतिथिदेवो भव इति। गृहागतस्य अतिथेः कृते यथायोग्येन संस्कारेण भगवान् अपि तृप्तो भवति इति अस्माकं पारम्परिकी धारणा। भगवता याज्ञवल्क्येन आपोषणक्रिया समाप्त्यनन्तरम् अतिथिसत्कारं कुर्यादिति कथयति। तन्मतानुसारम् अतिथित्वेन वर्णानां देयं शक्त्यानुपूर्वशः अप्रणोद्योतिथिः सायम् अपि वाग्भूतृणोदकैः इति। तथैव मनुरपि गृहस्थस्य गृहे अतिथीनाम् अभ्यागतानां च कृते उपवेशनाय आसनं, पानाय हस्तपदधौताय च जलं, मधुरवचनं च कदाचित् अपि न उच्छिद्यन्ते इति उच्यते इति कथयति। अर्थात् अशक्ते अतिथिसेवाकर्मणि कदाचित् अपि जलादिदानेषु आत्मनः अशक्तभावं न प्रकटयेत्। तत्रैव मनुवचनं यत् तृणानि भूमिरुदकं वाक्चतुर्थी च सुनृता एतान्यपि शतां गेहे नोच्छिद्यन्ते कदाचन। अतिथीनां कृते सर्वश्रेष्ठस्य वस्तुनः दानं कर्तव्यमिति याज्ञवल्क्यस्य मतं। तदर्थं वेदज्ञस्य ब्राह्मणस्य गृहम् आगते मधुपर्कादिभिर्विधिभिः महोक्षैः महाजैः च पूजा कर्तव्येति याज्ञवल्क्यस्य विचारः। स तत्र कथयति यत् महोक्षं वा महाजं वा श्रोत्रियाय उपकल्पयेत् सत्क्रियान्वासनं स्वादु भोजनं सुनृतं वचः। भगवता पराशरेण अतिथिसत्कारस्य महत्त्वं विशिष्य बहुनि वचनानि उक्तानि। तन्मतानुसारम् अतिथिः भग्नाशु भूत्वा कदाचित् अपि न प्रत्यावर्तेत। तस्य प्रत्यावर्तनेन गृहस्थस्य पितृपुरुषाः अपि अतृप्ताः भवन्ति। तथैव स कथयति यत् अतिथिर्यस्य भग्नाशु गृहात् प्रति निवर्तते पितरस्तस्य नाश्नन्ति 10-15 च वर्षाणि। श्राद्धं नाम अदनीयस्य तत्स्थानीयस्य वा द्रव्यस्य प्रेतोद्देश्येन त्यागम्। अर्थात् इहलोकात् परलोकं प्रति गतानां कृते
तत्पुत्रपौत्रादिभिः समर्प्यमाणानि अदनीयादीनि द्रव्याणि श्रद्धया च दानं श्राद्धमेव भवति। अत्र प्रेतशब्देन प्रकर्षेण अस्माल्लोकात् परलोकं प्रति गतः इति बोध्यते। श्राद्धं वस्तुतः पितृपुरुषाणां कृते, मातॄणां कृते, मातामहादीनां च कृते वृद्धिकर्मणि च प्रदीयते। श्राद्धभेदः। श्राद्धं सामान्येन द्विविधं, पार्वणम् एकोदिष्टं चेति। तत्र त्रिपुरुषोद्देश्येन यत् क्रियते तत् पार्वणम्, एकपुरुषोद्देश्येन क्रियमाणम् एकोदिष्टं। पुनश्च इदं त्रिविधं नित्यं, नैमित्तिकं, काम्यं चेति। तत्र नित्यं नियत उपाधौ चोदितम् अहरः अमावास्याष्टकादिषु क्रियमाणं श्राद्धम्, अनियतनिमित्तोपाधौ अनुष्ठितं नैमित्तिकं। यथा पुत्रजन्मादिषु क्रियमाणं श्राद्धं फलकामनोपाधौ क्रियमाणं श्राद्धं काम्यं भवति। यथा स्वर्गादिकामानां कृत्तिकादिनक्षत्रेषु तिथिषु च अनुष्ठीयमानानि श्राद्धानि। इदमेव श्राद्धं पुनः पंचधा विद्यन्ते। तद् यथा अहरः श्राद्धं, पार्वणश्राद्धं, वृद्धिश्राद्धं, एकोदिष्टश्राद्धं, सपिण्डीकरणश्राद्धं चेति। अहरः श्राद्धविषये पितृमनुष्येभ्यः प्रत्यहं समर्प्यमाणम् अन्नादिकम् उच्यते। तत्र भगवता मनुना स्पष्टं निगदितं यत् कुर्यादहरः श्राद्धम् अन्नाद्येन उदकेन वा पयोमूलफलैर्वापि पितृभ्यः प्रीतिमावहन इति। अपि च एतेषां श्राद्धानां कालाः अपि तत्रैव प्रतिपाद्यन्ते भगवता याज्ञवल्क्येन यत् अमावास्याष्टका वृद्धिः कृष्णपक्षोऽयनद्वयं द्रव्यं ब्राह्मणसम्पत्तिर्विषुवत् सूर्यसंक्रमः व्यतिपातो गजच्छायाग्रहणं चन्द्रसूर्ययोः श्राद्धं प्रति रुचिश्चैव श्राद्धकालाः प्रकीर्तिताः। श्राद्धे कर्माणि श्राद्धफलं। पितृद्देश्यकतर्पणेन तर्पयिता पितॄन् पूजयति। पंचमहायज्ञेषु अस्य अन्तर्भावत्वेन नित्यं देवयजनवत् पितृयजनं नित्यं भवत्। देवयज्ञे वैश्वदेवो अन्तर्भवति। तत्सम्पादनात् परं शिष्टः भक्ष्यो पदार्थः अमृतसंज्ञां लभते। पितृतर्पणे विनियुक्तानां पदार्थानां पितृच्छिष्टत्वेन शिष्टः पदार्थः विद्यसंज्ञां धारयति। गृहस्थः प्रत्यहम् एतयोः पितृदेवयोः उच्छिष्टं सेवेत इति मनुना अभाणि। नित्य पितृतर्पणस्य स्वरूपविकासेन श्राद्धस्वरूपं समुद्भूतम्। सांवत्सरिक श्राद्धादि अस्य तर्पणस्य विकसितरूपं। धर्मशास्त्रेषु विहितानि निखिलानि श्राद्धकर्माणि तर्पणतः प्रकारप्रकारैर्विस्तृतानि परम्परा श्रुतिमूलतां चुम्बति। आपाततः पितरो अत्र पूज्यन्ते, ते देवाः तेभ्यो द्रव्याणि दीयन्ते इति अस्य हृदयम्। श्राद्धकाले वस्तुतः देवानां पितॄणां च कर्माणि भवन्ति। श्राद्धदिवसस्य पूर्वाह्नः देवानां कालः, अपराह्नश्च पितॄणामिति। श्राद्धपूर्वदिने ब्राह्मणान् निमन्त्र्य श्राद्धदिवसे देवानाम् उद्देश्येन पितॄणामुद्देश्येन च ब्राह्मणान् भोजयित्वा तेषां निराजनादिकं कृत्वा संतोषयेत्। पुनश्च पितृभ्यः प्रीतिम् आवहन् पिण्डादिकं प्रदद्यातिथि। श्राद्धस्य तर्पणस्य पिण्डस्य च महत्वपूर्णानि कार्याणि भवन्ति। वस्तुतः स्वधानिनयनम् एव प्रमुखं कर्म भवति। एतेषां कर्मणाम् अनुष्ठानेन फलानि अपि यथेष्टानि प्राप्यन्ते इति उच्यते याज्ञवल्क्येन। तद् यथा पार्वणश्राद्धेन फलं यत् दातारो न अभिवर्धन्तां वेदः सन्ततिरेव च श्रद्धा च नु व्यगमद्बहु देयं च नु अस्त्विति। पुनश्च विप्रविसर्जनकाले विप्रेभ्यः प्रार्थना अपि क्रियते। श्राद्धस्य फलविषये शास्त्रेषु बहुवचनानि दृश्यन्ते। यदि खलु श्राद्धानि सम्यक् अनुष्ठास्यन्ते तर्हि नूनमेव तेषां फलम् अपि सम्यक् भवेत् इति भारतीयधार्मिकपरम्परायां विश्वासः। तत्रैव उच्यते भगवता याज्ञवल्क्येन यत् स्वर्गं ह्यपत्यं ओजश्च शौर्यं क्षेत्रं बलं तथा
पुत्रं श्रैष्ठ्यं च सौभाग्यं समृद्धिः मुख्यतां शुभं प्रवृत्तचक्रतां चैव वाणिज्यप्रभृतीनपि अरोगित्वं यशो वीतशोकतां परमां गतिं धनं वेदान्भिषक्सिद्धिं कुप्यं गा अजाविकम् अश्वानो यूजश्च विधिवद् यः श्राद्धं संप्रयच्छति कृत्तिकादिभरण्यन्तं स कामान् आप्नुयाद् इमान् आस्तिकः श्रद्धानश्च व्यपेत मदमत्सरः इति। दानस्य उपयोगिता च स्वस्वत्वनिवृत्तिः परस्वत्वपत्तिः दानं स्वत्वे सति यद्द्रव्यम् अन्यस्मै आत्यन्तिकरूपेण दीयते तदेव दानं भवति। तदेव उच्यते भगवन्तभास्करे दानमयूखे यत् परसत्वोत्पत्त्यन्तु द्रव्यत्यागः दानं। वस्तुतः यस्मिन् द्रव्ये यथेष्ट विनियोगार्हत्वं वर्तते तदेव द्रव्यम् अन्यस्मै दातुं शक्यते, तदेव दानपदवाच्यं भवति। देवलवचनानुसारं श्रद्धया पात्रे यत् प्रतिपादितं भवति तदेव दानं। तद्यथा अर्थानाम् उदिते पात्रे श्रद्धया प्रतिपादनं दानम् इत्यभिनिर्दिष्टं व्याख्यानं तस्य कथ्यते। अपि च व्यासोऽपि सम्यगुचिबान यद्ददासि विशिष्टेभ्यो यदस्नासि दिने दिने तत्ते वित्तमहं मन्ये शेषं कस्यापि रक्षसि। ग्रासाद् अपि च व्यासोऽपि सम्यगुचिबान यद्ददासि विशिष्टेभ्यो यदस्नासि दिने दिने तत्ते वित्तमहं मन्ये शेषं कस्यापि रक्षसि। ग्रासादर्धम् अपि ग्रासम् अर्थिभ्यः किं न दीयते इच्छानुरूपो विभवः कदा कस्य भविष्यति इति। दानलक्षणं दानप्रसंगे कस्मै दातव्यम् इति विचारः सर्वैः कृतः। वस्तुतः सत्पात्रे एव दानं कर्तव्यम् इति भगवतः याज्ञवल्क्यस्य मतं। तत्र धर्मस्य कारकहेतुरूपेण देशकाल उपायेन श्रद्धया यद्द्रव्यं पात्रे प्रदीयते तत्रैव धर्मो भवति इति उच्यते। पात्रं च कथं ज्ञातव्यम् इति विचिकित्सायां भगवान् याज्ञवल्क्यः कथयति यत् न विद्यया केवलया तपसा वापि पात्रता यत्र वृत्तम् इमे चोभे तद्धि पात्रं प्रकीर्तितम्। अनेनैव प्रकारेण ब्राह्मणाय दानं कर्तव्यं। तच्च दानम् आदौ जलं दत्त्वा ततः परं वस्तु दद्यात्। पुनस्तत्र जलं दातव्यं। तेन प्रकारेण दत्ते तद्दानं मेरुणा समं तज्जलञ्च सागरोपमं भवति इति शास्त्रसिद्धान्तः। कानि द्रव्याणि दातव्यानि इत्यस्मिन् विषये उच्यते शक्त्यनुसारम् एव दानं दातव्यम्। अस्मिन्नेव प्रसंगे प्रत्यहं पात्रे श्रद्धापूर्वकं विशेषतः याचितेनापि स्वशक्तितः दद्यात् इति भारतीयधार्मिकपरम्परायां विश्वासो वर्तते। समस्तेषु दानेषु गोदानं सर्वश्रेष्ठं। तत्र उच्यते याज्ञवल्क्येन हेमशृङ्गे सफैरौप्यैः सुशीला वस्त्रसंयुता सकांस्य पात्रा दातव्या क्षीरिणी गौः सदक्षिणा इति। दानस्य किं फलम् इति उच्यते अस्याः दाता रोमसंख्याकान् वत्सरान् स्वर्गफलम् आप्नोति। कपिलायाः गोदाने सप्तकुलपर्यन्तं च तारयति। एवमेव प्रकारेण भूदानादिभिः स्वर्गप्राप्तिः गृह धान्य छत्र उपानत यान वृक्ष सज्यादिदानेन अनन्तं सुखं लभते। एवमेव प्रकारेण दानं भारतीय धार्मिक परंपरायां महत्वपूर्णं स्थानं गृह्णाति। इष्टापूर्तं भारतीय धार्मिक परंपरायां इष्टापूर्तस्य चर्चा बहुत्र दृश्यते। राजा राज्यशासनकाले अन्ये च श्रेष्ठिनः स्वस्य धर्मवृद्ध्यर्थं प्रदानं सुखस्वाच्छन्द्यार्थं च तेषाम् उपकाराय हर्म्य अट्टालिका आराम तडाग देवतायतन मार्ग प्रभृतीनां निर्माणं तेषाञ्च प्रतिष्ठां कृत्वा उत्सर्जयन्ति। एतेषां पूर्तत्वम् इति शास्त्रेषु उच्यते। इष्टञ्च यज्ञादिलक्षणं भवति। यज्ञैः वस्तुतः निःश्रेयसः प्राप्ति भवति। अस्मिन् प्रसंगे कालिकापुराणे उच्यते यत्
इष्टापूर्तौ स्मृतौ धर्मौ श्रुतौ वैशिष्टसम्मतौ प्रतिष्ठाद्यं तयोः पूर्तम् इष्टं यज्ञादिलक्षणम् इति। भुक्तिमुक्तिप्रदं पूर्तम् इष्टं भोगार्थसाधनं। तत्र प्रतिष्ठाद्यं नाम देवता प्रतिष्ठा, जलाशय उत्सर्गादिश्च भवन्ति। महाभारते अपि त्रेतायां धर्मनिर्देशपुरस्सरम् अन्नदानादीनाम् अपि पूर्तत्वम् इति उक्तम् अस्ति। तत्रैव अन्तर्विद्यां यद्दानं तदिष्टम् इति अभिधीयते। त्रेतायां नाम अग्नित्रये इति। तद्वचनं यथा एकाग्नि कर्महवनं त्रेतायां यत्र ह्रूयते अन्तर्विद्यां च यद्दानम् इष्टं तद् अभिधीयते। वापि कूपतडागानि देवतायतनानि च अन्नप्रदानम् आरामः पूर्तं आर्याः प्रचक्ष्यन्ते। इष्टापूर्तेः फलं मानवस्य ऐहिकं पारत्रिकं च हितसाधनं भवति। इष्टेन स्वर्गरूपकं फलं पूर्तेन भोक्तिः मुक्तिः प्राप्तिर्भवति इति उच्यते। वस्तुतः मानवः स्वस्य कृते न जीवति, अपि च अन्यस्य जनसमाजस्य कृते तस्य जीवनमेव उद्दिष्टं भवति। मोक्षः धर्मस्य परमं फलं भवति। मोक्षः मोक्षश्च पुरुषार्थचतुष्टयेषु अन्तिमः चरमश्च पुरुषार्थः। अस्य पुरुषार्थस्य साधनाय आत्मप्रयत्नपरः भवितव्यः। तस्मिन् विषये योगवासिष्ठे सम्यक् उक्तम् अस्ति यत् बुद्ध्यैव पौरुषफलं पुरुषत्वमेतत् आत्मप्रयत्नपरतैव सदैव कार्या नैयाः ततः सफलतां परमां मथाशौ यत् सच्छास्त्रसाधुजनपण्डितसेवनेन। अर्थकामौ परित्यज्य धर्मे सम्यग् आत्माभिनिवेशनेन मोक्षम् अवाप्यते। श्रेयसम् उद्दिश्य धर्मस्य अनुष्ठानं सततम् एव कर्तव्यम्। श्रेयः पुनः अभ्युदयेन वेदमूलकस्य सनातनधर्मस्य अनुष्ठानेन स्वर्गप्राप्तिः भवति। सा वै स्वर्गप्राप्तिः मोक्षमेव। वस्तुतः मोक्षं द्विविधं, निर्वाणपदप्राप्तिः हरिभक्तिप्राप्तिश्च। वैष्णवः यत्र हरिभक्त्या मोक्षं वाञ्छन्ति तत्रैव अन्ये श्रुतिस्मृत्युक्तैः कर्मभिः मोक्षं मुक्तिं वा प्राप्नुवन्ति इति ब्रह्मवैवर्तपुराणे उच्यते। तद्यथा मुक्तिस्तु द्विविधा साध्वी श्रुत्युक्ता सर्वसम्मता निर्वाणपददात्री च हरिभक्तिप्रदा नृणाम्। हरिभक्तिस्वरूपाच्च मुक्तिं वाञ्छन्ति वैष्णवः, अन्ये निर्वाणरूपाच्च मुक्तिमिच्छन्ति साधवः इति। ज्ञानं भारतीय धार्मिक परंपरायां ज्ञानात् केचन मुक्तिं वाञ्छन्ति, अपरे कर्मणा। ज्ञानञ्च यथार्थज्ञानम् अयथार्थज्ञानम् इति भेदेन द्विविधं भवति। सम्यक् ज्ञानेन सच्चरित्रद्वारा सदसद्रूपेण च भेदनिरूपणेन परमसत्तायाः परमेश्वरस्य चावाप्तिर्भवति इति धार्मिकसिद्धान्तः। सामग्रिकरूपेण जीवनस्य परमोत्कर्षसाधननिमित्तम् आत्मोन्नतिः अपेक्षते इति अपि अपरा युक्तिः। वस्तुतः आत्मज्ञानेन आत्मवत् सर्वभूतानि इति नियमानुसारं सर्वं द्रष्टुं शक्नुयात्, सर्वञ्च सम्पादयितुं समर्थो भवेत्। तदेव ज्ञानं मोक्षस्य अपरः उपाय इति दार्शनिकानां सिद्धान्तः। धार्मिक परंपरायाम् आह्निक कर्मणां महत्वपूर्णं स्थानं वर्तते। आह्निक कर्मसु पंचमहायज्ञाः अंतर्भवन्ति। तेषां विचारो अत्र विषयेऽस्मिन् संक्षेपेण प्रतिपादितो वर्तते। परिवारस्य पोषणं मानवस्य कर्तव्यं भवति। सच्चरित्रशिक्षणेन तत्संस्कारेण शिक्षया च सन्नागरिकाः भवन्ति लोकाः। अस्मिन्नेव प्रसंगे गृहागतस्य अतिथेः सत्कारमपि कर्तव्यमिति अस्माकं भारतीया परंपरा वर्तते। अतिथि सत्कारद्वारा गृहस्थः सामाजिकम् उत्तरदायित्वं निर्वाहयति। श्राद्धदानयोः विचारो अपि अस्मिन् पाठे सम्यक् कृतो वर्तते। जनकल्याणकारकानाम् इष्टापूर्तानां चर्चा अस्मिन् पाठे संक्षेपेण दत्ता अस्ति।
मोक्षः जीवनस्य चरमं लक्ष्यं भवति। पुरुषार्थेषु अपि मोक्षस्य स्थानं महत्तरं वर्तते। ज्ञानं च मोक्षं प्रेरयति। अतः ज्ञानमोक्षयोः विचारः अस्मिन् पाठे संक्षेपेण कृतो वर्तते। धन्यवादः।